अथ 74तमः सर्गः। ताम् तथा गर्हयित्वा तु मातरम् भरतस्तदा रोषेण महताविष्टः पुनरेवाब्रवीद्वचः। राज्याद्भ्रंशस्व कैकेयि नृशंसे दुष्टचारिणी परित्यक्तासि धर्मेण मामृतम् रुदती भव। किम् नु ते दूषयद्रामो राजा वा भृशधार्मिकः ययोर्मृत्युर्विवासश्च त्वत्कृते तुल्यमागतौ। भ्रूणहत्यामसि प्राप्ता कुलस्यास्य विनाशनात् कैकेयि नरकम् गच्छ मा च तातसलोकता। यत्त्वया हीदृशम् पापम् कृतम् घोरेण कर्मणा सर्वलोकप्रियम् हित्वा ममाप्यापादितम् भयम्। त्वत्कृते मे पिता वृत्तो रामश्चारण्यमाश्रितः अयशो जीवलोके च त्वयाहम् प्रतिपादितः। मातृरूपे ममामित्रे नृशंसे राज्यकामुके न तेऽहमभिभाष्योऽस्मि दुर्वृत्ते पतिघातिनी। कौसल्या च सुमित्रा च याश्चान्या मम मातरः दुःखेन महताविष्टास्त्वाम् प्राप्य कुलदूषिणी। न त्वमश्वपतेः कन्या धर्मराजस्य धीमतः राक्षसी तत्र जातासि कुलप्रध्वंसिनी पितुः। यत्त्वया धार्मिको रामो नित्यम् सत्यपरायणः वनम् प्रस्थापितो वीरः पिता पितृदिवम् गतः। यत्प्रधानासि तत्पापम् मयि पित्रा विना कृते भ्रातृभ्याम् च परित्यक्ते सर्वलोकस्य चाप्रिये। कौसल्याम् धर्मसंयुक्ताम् वियुक्ताम् पापनिश्चये कृत्वा कम् प्राप्स्यसे ह्यद्य लोकम् निरयगामिनी। किम् नावबुध्यसे क्रूरे नियतम् बन्धुसंश्रयम् ज्येष्ठम् पितृसमम् रामम् कौसल्यायात्मसम्भवम्। अङ्गप्रत्यङ्गजः पुत्रो हृदयाच्चाभिजायते तस्मात् प्रियतरो मातुः प्रिया एव तु बान्धवाः। अन्यदा किल धर्मज्ञा सुरभिः सुरसम्मता वहमानौ ददर्शोर्व्याम् पुत्रौ विगतचेतसौ। तावर्धदिवसं श्रान्तौ दृष्ट्वा पुत्रौ महीतले रुरोदपुत्रशोकेन बाष्पपर्याकुले क्षणम्। अधस्ताद्व्रजतस्तस्याः सुरराज्ञो महात्मनः बिन्दवः पतिता गात्रे सूक्ष्माः सुरभिगन्धिनः। दरीक्षमाणस्ताम् शक्रो ददर्श सुरभिम् स्थिताम् आकाशे विष्ठिताम् दीनाम् रुदतीम् भृशदुःखिताम्। ताम् दृष्ट्वा शोकसन्तप्ताम् वज्रपाणिर्यशस्विनी इन्द्रः प्राञ्जलिरुद्विग्नः सुरराजोऽब्रवीद्वचः। भयम् कच्चिन्न चास्मासु कुतश्चिद्विद्यते महत् कुतो निमित्तः शोकस्ते ब्रूहि सर्वहितैषिणी। एवमुक्ता तु सुरभिः सुरराजेन धीमता प्रत्युवाच ततो धीरा वाक्यम् वाक्यविशारदा। शान्तम् पापम् न वः किञ्चित् कुतश्चिदमराधिपा अहम् तु मग्नौ शोचामि स्वपुत्रौ विषमे स्थितौ। एतौ दृष्ट्वा कृशौ दीनौ सूर्यरश्मिप्रतापितौ बध्यमानौ बलीवर्दौ कर्षकेण दुरात्मना। मम कायात् प्रसूतौ हि दुःखितौ भारपीडितौ। यौ दृष्ट्वा परितप्येऽहम् नास्ति पुत्रसमः प्रियः यस्याः पुत्रसहस्रैस्तु कृत्स्नम् व्याप्तमिदम् जगत्। तान् दृष्ट्वा रुदतीम् शक्रो न सुतान्मन्यते परम्। इन्द्रो ह्यश्रुनिपातम् तम् स्वगात्रे पुण्यगन्धिनम् सुरभिम् मन्यते दृष्ट्वा भूयसीम् तामिहेश्वरः। समाप्रतिमवृत्ताया लोकधारणकाम्यया श्रीमत्या गुणमुख्याया स्वभावपरिचेष्टया। यस्याः पुत्रसहस्राणि सापि शोचति कामधुक् किम् पुनर्या विना रामम् कौसल्या वर्तयिष्यति। एकपुत्रा च साध्वी च विवत्सेयम् त्वया कृता तस्मात् त्वम् सततम् दुःखम् प्रेत्य चेह च लप्स्यसे। अहम् त्वपचितिम् भ्रातुः पितुश्च सकलामिमा वर्धनम् यशसश्चापि करिष्यामि न संशयः।
आनाय्य च महाबाहुम् कोसलेन्द्रम् महाबलम् स्वयमेव प्रवेक्ष्यामि वनम् मुनिनिषेवितम् न ह्यहम् पापसङ्कल्पे पापे पापम् त्वया कृतम् शक्तो धारयितुम् पौरैरश्रुकण्ठैर्निरीक्षितः सा त्वमग्निम् प्रविश वा स्वयम् वा विषदण्डकान् रज्जुम् बध्वाथवा कण्ठे न हि तेऽन्यत्परायणम् अहमप्यवनीम् प्राप्ते रामे सत्यपराक्रमे कृतकृत्यो भविष्यामि विप्रवासितकल्मषः इति नाग इवारण्ये तोमराङ्कुशतोदितः पपात भुवि सङ्क्रुद्धो निःश्वसन्निव पन्नगः संरक्तनेत्रः शिथिलाम्बरस्तथा विधूत सर्वाभरणः परन्तपः बभूव भूमौ पतितो नृपात्मजः शचीपतेः केतुरिवोत्सवक्षये इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 74तमः सर्गः।